अथ श्रीललितोपाख्याने अष्टादशोऽध्यायः। भण्डासुरसेनासन्नाहः। श्रीहयग्रीव उवाच। अथ श्रीललितासेना निस्साणप्रतिनिस्वनः उच्चचालासुरेन्द्राणामुद्धतो दुन्दुभिस्वनः। तेन मर्दितदिक्केन क्षुभ्यद्गर्भोपयोधिना बधिरीकृतलोकेन चकम्पे जगतां त्रयी। मर्दयन् ककुभां बृन्दं भिन्दन् भूधरकन्दरान् बवृधे गगनाभोगे दैत्यनिस्साणनिस्वनः। महानरहरिक्रोध हुंकारोद्धतमध्वनिः बिरसं बिररासोच्चैर्बिबुधद्वेषि झल्लरी। ततः किल किलाराव मुखरा दैत्यकोटयः समनह्यन्त संक्रुद्धाः प्रतितां परमेश्वरीम्। कश्चिद् रत्नविचित्रेण बर्मणा छन्न विग्रहः चकाशे जंगम इव प्रोत्तुंगोरोहणाचलः। कालरात्रिमिवोदग्रां शस्त्राकारेण गोपिताम् अधुनीतभटः कश्चित् अतिधौतां कृपाणिकाम्। उल्लासयन् कराग्रेण कुन्तपल्लवमेकतः आरूढतुरगो बीथ्यां चारिभेदं चकारः। केचिदारुरुहुर्योधा मातङ्गांस्तुङ्गवर्ष्मणः उत्पातवातसम्पातप्रेरितानिव पर्वतान्। पट्टसैर्मुद्गरैश्चैव भिदुरैर्भिन्दिपालकैः द्रुघणैश्च भुशुण्डीभिः शणैर्मुसलैरपि गदाभिश्च शतघ्नीभिस्त्रिशिखैर्विशिखैस्तथा अर्धचक्रैर्महाचक्रैर्वक्त्रास्त्रैरुरगाननैः फणिशीर्षप्रभेदैश्च धनुर्भिः शार्ङ्गधन्विभिः दण्डैः क्षेपणिकाशस्त्रैर्वज्रबाणैर्घरट्टकैः यवमध्यैर्मुष्टिमध्यैर्वलयैः खण्डलैरपि कट्टरैः कोणमध्यैश्च फणिदन्तैः परश्वधैः पाशायुधैः पाशतुण्डैः काकतुण्डैः सहस्रशः एवमाधिविरत्युग्रैरायुधैर्जीवहारिभिः परिकर्मितहस्ताग्रा बर्मिता दैत्यकोटयः अश्वारोहा गजारोहा गर्धवारोहिणः परे उष्ट्रारोहा बृकारोहाः शुनकारोहिणस्तथा काकाधिरोहिणो गृध्रारोहाः कंकाधिरोहिणः व्याघ्राधिरोहाश्च परे तथा सिंहाधिरोहिणः शरभारोहिणश्चान्ये भेरुण्डारोहिणः परे सूकरारोहिणो ब्यालारूढाः प्रेताधिरोहिणः एवं बाहिभिर्ललितां प्रति प्रचेले प्रबलक्रोधसम्मूर्छितनिजाशयैः कुटिलाक्षश्च मूभर्ता दुर्मदं नाम दानवम् दशाक्षौहिणिकायुक्तं प्राहिणोल्ललितां प्रति दिधक्षुभिरिवाशेष विश्वं सह बलोत्कटैः
भटैर्युक्तः ससेनानीर्ललिताभिमुखो ययौ भिन्दन् पटः सम्रावैश्चतुर्दश जगद्दरीम् अट्टहासं वितन्वानो दुर्मुखः स्तन्मुखो ययौ अथ भण्डासुराज्ञप्तः कुटिलाक्षो महाबलः शून्यकस्य पुरद्वारे प्राचीने समकल्पयत् रक्षणार्थं दशाक्षौहिण्युपेतं तालजङ्घकम् अवाचीने पुरद्वारे दशाक्षौहिणी संयुतम् नाम्ना तालभुजं दैत्यं रक्षणार्थमकल्पयत् प्रतीचीने पुरद्वारे दशाक्षौहिणी संयुतम् तालग्रीवं नाम दैत्यं रक्षणार्थमकल्पयत् उत्तरे तु पुरद्वारे तालकेतुं महाबलम् आदिदेश सुरक्षार्थं दशाक्षौहिणी संयुतम् पुरस्य सालवलये कटिशीर्षकभेष्मषु मण्डलाकारतो वस्तुं दशाक्षौहिणीमादिशत् एवं 50 कृत्वा क्षौहिणीभिस्तु रक्षणम् शून्यकस्य पुरस्यैव तद्वृत्तं स्वामिने वदत् कुटिलाक्षौ उवाच देव त्वदाज्ञया दत्तं सैन्यैर्नगररक्षणं दुर्मदः प्रेषितः पूर्वं तां दुष्टां ललितां प्रति अस्मत्किङ्करमात्रेण सुनिरासा हि सा बला तथापि राज्ञामाचारः कर्तव्यं पुररक्षणम् इत्युक्त्वा भण्डदैत्येन्द्रं कुटिलाक्षोऽतिगर्भितः स्वसैन्यं सज्जयामास सेनापतिभिरन्वितः सम्पत्करीकृत दुर्मदबधः यस्तु सम्प्रेषितः पूर्वं कुटिलाक्षेण दानवः स ध्वनन्ध्वजिनीयुक्तो ललिता सैन्यमक्षिणोत् कृत्वा किल किलारावं भटास्तस्य सहस्रशः दोधूयमानैरसिभिर्निपेतुः शक्तिसैनिके ताश्च शक्तय उद्दण्ड स्फुरिताट्टहसस्वनाः देदीप्यमानशस्त्राभाः समयुध्यन्त दानवैः शक्तीनां दानवानां च संक्षोभितजगत्त्रयं समवर्तत संग्रामो धूलिग्रामं तदाम्बरम् रथवंशेषु मूर्च्छन्त्यः करिकर्णैः प्रचालिताः अश्वनिश्वासविक्षिप्ता धूलयः प्रजुघूर्णिरे तमापतन्तमालोक्य दृप्ताक्षौहिणी संवृतम् सम्पत्करी त्वतिक्रोधादभिदुद्रावसङ्गरे सम्पत्करी समानाभिः शक्तिभिः समधिष्ठिताः अश्वाश्च दन्तिनो मत्ता व्यमृदन् दानवीं चमूम् अन्योन्यं तुमुले युद्धे जाते किल किलारवे धूलीषु धूयमानासु ताड्यमानासु भेरिषु इतस्ततः प्रववृधे रक्तसिन्धुर्महीयसी शक्तिभिः पात्यमानानां दानवानां सहस्रशः ध्वजानि लुठितान्यासन् बिलूनानि शिलीमुखैः विस्रस्तत्तत्तचिह्नानि समं छत्रकदम्बकैः
रक्तारुणायां युद्धोर्व्यां पतितैश्छत्रमण्डलैः आलम्भितुलनां सन्ध्या रक्ताभ्रहिमरोचिषा ज्वालाकलापाः कल्पाग्नेरिव बारिपयोनिधेः दैत्यसैन्यानि निबहाः शक्तीनां पर्यवारयन् शक्तिच्छटोज्ज्वलच्छत्र धारा निष्कृत्तकन्धराः दानवानां रणतले निपेतुर्मुण्डमण्डलाः दष्टोष्टैर्भ्रिकुटीक्रूरैः क्रोधसंरक्तलोचनैः मुण्डैरखण्डमभवत् सङ्ग्रामधरणीतलम् एवं प्रवृत्ते समरे जगच्चक्रभयङ्करे शक्तयो भृशसङ्क्रुद्धा दैत्यसेनाममर्दयन् इतस्ततः शक्तिशस्त्रैस्ताडिता मूर्छिता इति विनेदुर्दानवास्तत्र सम्पद्देवी बलाहताः अथ भग्नं समाश्वास्य निजं बलमरिन्दमः उष्ट्रमारुह्य सहसा दुर्मदोऽभ्यद्रवच्चमूम् दीर्घग्रीवः समुन्नम्रः पृष्ठे निष्ठुरतोदनः अधिष्ठितो दुर्मदेन बाहनोष्ट्रच्चचालः तमुष्ट्रबाहनं दुष्टमन्वयुः क्रुद्धचेतसः दानवानिश्वसत्सर्प भीमशस्त्रायुयुत्सया अवाकिरदसौ भल्लैरुल्लसत्फलशालिभिः सम्पत्करी चमूचक्रं वनं बार्भिरिवाम्बुदः तस्य दुस्सहसत्त्वस्य ताडिता बहुभिः शरैः स्तम्भिते वाभवत्सेना सम्पत्कर्याः क्षणं रणे अथ क्रोधारुणं चक्षुर्दधाना सम्पदम्बिका रणकोलाहलं नागमारूढा युध्यतामुना आलोलकङ्कणक्वाण रमणीयतरः करः तस्याश्च कर्षकोदण्ड मौर्वीमाकर्णमाहवे लघुहस्ततया तस्या नाकृष्टं न च मोक्षणं ददृशे धनुषश्चक्रात् केवलं शरधोरणिः अर्कांशुभरसम्पर्क स्फुरत् प्रतिफलत्फलाः शराः सम्पत्करी चापच्युताः समदहन्नरीन् दुर्मदस्य च तस्याश्च सुमहद्युद्धमुद्धतम् अभूदन्योन्यसङ्घट्ट सस्फुलिङ्गशिलीमुखम् प्रथमं प्रसृतैर्बाणैः सम्पद्देवी सुरद्विषोः अन्धकारः समभवत् तिरस्कुर्वन्नहस्करम् तदन्तरे च बाणानामतिसङ्घट्टयोनयः विस्फुलिङ्गा विदधिरे खद्योतभ्रमचातुरीम् तयाधिरूढः शुश्रोण्या रणकोलाहलः करी पराक्रमं बहुविधं दर्शयामास संगरे करेण कतिचिद्दैत्यान् पादाघातेन कांश्चन उदग्रदन्तमुसलाघातैरन्यांश्च दानवान् बालदण्डाहतैरन्यान् फीट्कारैरपरान् रिपून् गात्रव्यामर्दनैरन्यान् नखाघातैस्तथा परान् प्रथिमानाभिघातेन कांश्चिद्दैत्यान् विमर्दयन् चतुरं चरितं चक्रे
सम्पद्देवी मतङ्गजः स दुर्मदः क्रुधा रक्तदृष्टिरेकेन पत्रिणा सम्पत्करी मुकुटगं मणिमेकमपातयत् अथ क्रोधारुणदृशा तया मुक्तैः शिलीमुखैः भिक्षतो बक्षसि क्षिप्रं जीवितं दुर्मदो जहौ ततः किल किलारावं कृत्वा शक्तिचमूवरैः तत्सैनिकचरास्त्वन्ये निहता दानवोत्तमाः हता वशिष्ठा दैत्यास्तु शक्तिवाणखिलीकृताः पलायिता रणक्षोण्याः शून्यकं पुरमाश्रयन् अश्वारूढाकृत कुरुण्डवधः श्रीहयग्रीवोवाच तं वृत्तान्तं समाकर्ण्य संक्रुद्धो दानवेश्वरः प्रचण्डेन प्रभावेन दीप्यमान इवात्मनि स शीघ्रस्पर्शमुद्धूय खड्गमुग्रविलोचनः कुटिलाक्षं निकटगं बभाषे पृतनापतिम् कथं सा दुष्टवनिता दुर्मदं बलशालिनं निपातितवती युद्धे कष्ट एव विधेः क्रमः न सुरेषु न मर्त्येषु नोरगेन्द्रेषु यद्बलम् अभूत् प्रतिहतं सोऽपि दुर्मदो वलयाहतः तां दुष्टवनितां जेतुमाक्रष्टुं च कचे हठात् सेनापतिं कुरुण्डाख्यं प्रेषयाहव दुर्मदम् इति सम्बोधितस्तेन कुटिलाक्षो महाबलं कुरुण्डं चण्डदोर्दण्डमाजुहाव प्रभोः पुरः स कुरुण्डः समागत्य प्रणामं स्वामिने दिशत् उवाच कुटिलाक्षस्तं गच्छ सज्जय सैनिकम् मायायां चतुरोऽसि त्वं चित्रयुद्धविशारदः कूटयुद्धे च निपुणस्तां स्त्रियं परिमर्दय इति स्वामी पुरस्थेन कुटिलाक्षेण देशितः निर्जगामपुरात्तूर्णं कुरुण्डश्चण्डविक्रमः विंशत्यक्षोहिणीभिश्च समन्तात् परिवारितः मर्दयन् स महीगोलं हस्तिबाजिपदातिभिः दुर्मदस्याग्रजश्चण्डः कुरुण्डः समरं ययौ धूलिभिस्तुमुलीकुर्वन् दिगन्तं धीरमानसः शोकरोषाग्रहग्रस्तो जवनाश्वगतो ययौ शार्ङ्गं धनुः समादाय घोरटङ्कारनिस्वनं बवर्ष शरधाराभिः सम्पत्कर्या महाचमूं पापे मदनुजं हत्वा दुर्मदं युद्धदुर्मदं वृथा वहसि विक्रान्ति वललेशान्महामदम् इदानीमेव भवति मेभिर्नाराचमण्डलैः अन्तकस्य पुरीमद्य प्रापयिष्यामि पश्य माम् अतिहृद्यमतिस्वादु त्वद्वपुर्बल्लिनिर्गतम् अपूर्वमङ्गनारक्तं पिबन्तु रणपूतनाः ममानुजबधोत्थस्य प्रत्यवायस्य दुष्फलम् अधुना भोक्ष्यसे दुष्टे पश्य मे भुजयोर्बलम् इति सन्तर्जयन् सम्पत्करीं
करिवरस्थिताम् सैन्यं प्रोत्साहयामास शक्तिसेनाभिमर्दने अथ तां पृतनां चण्डीं कुरुण्डस्य महौजसः विमर्दयितुमुद्युक्ता स्वसैन्यं प्रोदसीसहत् अपूर्वाहवसञ्जातकौतुकाथ जगादताम् अश्वारूढा समागत्य स्नेहेनार्द्रमिदं वचः सखि सम्पत्करि प्रीत्या मम वाणी निशम्यताम् अस्य युद्धमिदं देहि मम कर्तुं गुणोत्तरे क्षणं सहस्वसमरे मयैवैष नियोत्स्यते याचितासि सखित्वेन नात्र संशयमाचर इति तस्या वचः श्रुत्वा सम्पद्देवी कृतस्मिता निवर्तयामास चमूं कुरुण्डाभिमुखोत्थिताम् अथ बालार्कवर्णाभिः शक्तिभिः समधिष्ठिताः तरंगा इव सैन्याब्धेस्तुरंगा बातरंहसः खरैः खुरपुटैः क्षोणीमुल्लिखन्तो मुहुर्मुहुः पेतुरेकप्रवाहेण कुरुण्डस्य चमूमुखे वल्गाविभागकृत्येषु संवर्तननिवर्तने गतिभेदेषु चारीषु पञ्चधारासु पातने प्रोत्साहने च संज्ञाभिः करपादाग्रयोनिभिः चतुराभिस्तुरङ्गस्य हृदयज्ञाभिराहवे अश्वारूढाम्बिका सैन्यशक्तिभिः सह दानवाः प्रोत्साहिताः कुरुण्डेन समयुध्यन्त दुर्मदाः एवं प्रवृत्ते समरे शक्तीनां च सुरद्विषाम् अपराजितनामानं हयमारुह्य बेगिनम् अभ्यद्रवद्दुराचारमश्वारूढा कुरुण्डकम् प्रचलद्वेणिसुभगा चलच्चन्द्रकलोज्ज्वला सन्ध्यानुरक्तशीतांशुमण्डली सुन्दरानना स्मयमानेव समरे गृहीतमणिकार्मुका अवाकिरञ्छरासारै कुरुण्डं तुरगासना तुरगारूढया क्षिप्ताः समाक्रान्तदिगन्तराः दिशो दश व्यानशिरे रुक्मपुङ्खाः शिलीमुखाः दुर्मदस्याग्रजः क्रुद्धः कुरुण्डश्चण्डविक्रमः विशिखैः शार्ङ्गनिष्ठ्यूतैरश्वारूढामवाकिरत् चण्डैः खुरपुटैः सैन्यं खण्डयन्नतिवेगतः अश्वारूढा तुरङ्गोऽपि मर्दयामास दानवान् तस्य हेषारवाद्दूरमुत्पाताम्बुदनिस्वनाः अमूर्च्छयन्ननेकानि तस्यानीकानि वैरिणः इतस्ततः प्रचलिता दैत्यचक्रे हयासना निजं पाशायुधं दिव्यं मुमोच ज्वलिताकृति तस्मात् पाशात् कोटिशोऽन्ये पाशा भुजगभीषणाः समस्तमपि तत्सैन्यं बद्ध्वा बद्ध्वाभ्यमूर्छयन् अथ सैनिकबन्धेन क्रुद्धः स च कुरुण्डकः शरेणैकेन चिच्छेद तस्यामणिधनुर्गुणम् छिन्नमौर्वि धनुस्त्यक्त्वा
भृशं क्रुद्धा हयासना अंकुशं पातयामास तस्य वक्षसि दुर्मतेः तेनांकुशेन ज्वलता पीतजीवितशोणितः कुरुण्डोऽन्यपतद्भूमौ वज्ररुग्ण इव द्रुमः तदंकुशविनिष्ठ्यूताः पूतनाः काश्चिदुद्भटाः तत्सैन्यं पाशनिष्पन्दं भक्षयित्वा क्षयं गताः इत्थं कुरुण्डे निहते विंशत्यक्षौहिणीपतौ हतावशिष्टस्तद्भृत्याः प्रपलायिषत द्रुतम् कुरुण्डं सानुजं युद्धे शक्तिसैन्यनिपातितं श्रुत्वा शून्यकनाथोऽपि निशश्वास भुजङ्गवत् इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे हयग्रीवागस्त्यसंवादे ललितोपाख्याने कुरुण्डवधो नाम 18 इति श्रीब्रह्माण्डमहापुराणे उत्तरभागे हयग्रीवागस्त्यसंवादे ललितोपाख्याने दुर्मदकुरुण्डवधो नाम 22